अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। केंद्रीय संस्कृत विश्वविद्यालयानां उत्कर्ष समारोहम् अभिलक्ष्य अयं यः त्रिदिवसीयः कार्यक्रमः आयोजितः वर्तते। तस्य द्वितीयदिवसे या सारस्वत चर्चा अस्मिन् सत्रे विधीयते। तस्य सत्रस्य सभाध्यक्षाः श्री वाल्मीकि संस्कृत विश्वविद्यालयस्य कुलपतयः मान्याः आचार्य रमेश भारद्वाज वर्याः, लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालय से कुलपतिचराः, साहित्य शास्त्र मर्मज्ञाः आचार्याः रमेश कुमार पांडेवर्याः, पुनश्च सुदूर केरल प्रदेशात् समागताः अस्माकम् एव विश्वविद्यालयस्य आचार्यचराः साहित्यशास्त्रिणः आचार्य पी.सी. माधवनवर्याः एवं जवाहरलाल नेहरू विश्वविद्यालयस्य आचार्याः अमरजीव लोचनवर्याः, कार्यक्रमस्य संचालकः लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालयस्य आचार्याः मान्याः आचार्य शिवशंकर मिश्रवर्याः एवं तिरुपतितः समागताः सन्ति अस्माकं मित्रवरः आचार्यः राधा गोविंद त्रिपाठीवर्यः मम सम्मुखम् अभिमंचं विराजमानाः सन्ति। अस्माकं विश्वविद्यालय केंद्रीय संस्कृत विश्वविद्यालयानां कुलपतयः पुनश्च बहूनां संस्कृत विश्वविद्यालयानां कुलपतयः कुलपतिचराः अन्येपि आचार्याः संस्कृतानुरागिणः छात्राश्च। वस्तुतः समयः अतिक्रान्तः वर्तते एवं बन्धनम् अस्ति समयस्य पालनीयमेव। आचार्यैः राजीव लोचन वर्यैः पुनश्च अस्माकं मुरलीमाधवन वर्यैः विषयविशेषम् अभिलक्ष्य का बहुशास्त्रीयता भवितुमर्हति इति स्वीयम् उद्बोधनं प्रदत्तं वर्तते। अहं शिक्षाशास्त्रस्य विद्यार्थी एवं तत्रैव अहं शिक्षणकार्यमपि करोमि। अतः अहं यः सम्प्रत्ययः वर्तते वस्तुतः बहुशास्त्रीयतायाः इत्युक्ते what is meant by multidisciplinarity अस्य अर्थः कः वर्तते एवं सम्प्रत्ययमं स्वीकृत्य बहूनि पदानि अस्माकं समक्षम् आयान्ति। ते पर्यायत्वेन एव वर्तन्ते वा अथवा तेषां किमपि वैशिष्ट्यं विशिष्टं लक्षणमपि किमपि वर्तते। एवं एषा या चर्चा अधुना प्रायः शिक्षाजगति वर्तते तस्य आधारः कः? तर्हि राष्ट्रीय शिक्षा नीति 2020 यत्र एतत् बलं प्रदत्तं वर्तते, यत् अधुना प्रायेण सर्वाणि अपि शिक्षा संस्थानानि बहुविषयकरूपेण एव भविष्यन्ति। स्टैंड अलोन इंस्टिट्यूशंस इति सम्प्रत्ययस्य अधुना चर्चा मास्तु। सत्यमपि वर्तते यत् वस्तुतः या शक्ति वर्तते शैक्षिकी सा शक्ति वस्तुतः किंचित् वितीर्णा भवति यथा स्टैंड एंड अलोन इंस्टिट्यूशंस भवन्ति। कश्चन प्रबन्धनस्य कृते अभियन्त्री कार्यस्य कृते पृथक् विधि महाविद्यालय अथवा संस्थानानि पृथक् सन्ति। किमर्थं न एतादृशः कश्चन समवायः स्यात् यत्र एते सर्वे समवेतः स्युः एवं किंचित् कोलैबोरेटिव रूपेण किंचित् मिलित्वा वस्तुतः
एषैव अवधारणा लक्ष्यते नवशिक्षानीत्यां यत् 2030 पर्यन्तं सर्वे अपि महाविद्यालयाः वा अथवा विश्वविद्यालयाः वा बहु विषयक महाविद्यालयाः भवेयुः इत्यस्य अयमपि अर्थः संस्कृतविश्वविद्यालयस्य कृते विशिष्ट महत्त्वं ददाति। यतोहि अधुना संस्कृतविश्वविद्यालयैः अपि भारतीयज्ञानपरम्परायाः रक्षणं क्रियमाणं वर्तते एव, परन्तु अधुना आधुनिक या ज्ञानपरम्परा वर्तते द्वयोः परम्परयोः किमपि सम्मेलनं सम्मिश्रणं करणीयं स्यात्, तदानीमेव आधुनिके युगे प्रगतिः कर्तुं शक्यते। तत् शैक्षिकप्रगतिः वा स्यात् आर्थिकी वा स्यात्। वस्तुतः शिक्षानीतौ बहु सम्यक् किञ्चित् उक्तं वर्तते, अहम् अक्षरशः तथा उद्धरणं ददामि। भारते समग्रतया बहुविषयकरूपेण अध्ययनं काचित् प्राचीना परम्परा विद्यते। तक्षशिला नालन्दा इत्यादि विश्वविद्यालयादारभ्य एतादृश व्यापक साहित्यं विद्यते यत् विभिन्नक्षेत्रीयविषयान् अपि संयोजयति। प्राचीनभारतीयसाहित्यं भानभट्टस्य कादम्बरी शिक्षायाः चतुष्षष्टिः कलाः ज्ञानरूपेण वर्णयति। अनन्तरं ये के अपि शैक्षिकविषयाः भवितुमर्हन्ति, शास्त्राणि भवितुमर्हन्ति, उपशास्त्राणि भवितुमर्हन्ति, तेषां समेषामपि नामग्रहणम् अस्यां नीतौ दृश्यते। तदेव अस्य महत्त्वं प्रददाति। एतत् किमर्थम् उक्तं चेत् यत् यत् किमपि शास्त्रं ज्ञानं वर्तते वस्तुतः अस्माकं परम्परायां तत् अस्ति एव, कुतश्चित् बहिस्तात् एव तत् स्वीकरणीयं तत् नास्ति। परन्तु यथा अस्माकं यः वस्तुतः भावना वर्तते ज्ञानं कुतः अपि आगच्छेत् अस्माभिः स्वीकरणीयम्। अतः यदि आधुनिकज्ञानपरम्परायाः मिश्रणमपि करणीयं चेत् छात्रस्य अभ्युदयाय छात्रस्य प्रगत्यै अपेक्षितं वर्तते चेत् अवश्यमेव स्वीकरणीयम्। अधुना वस्तुतः बहुविषयकता इत्येव शब्दः इत्येव पदम् अधुना शिक्षाजगति प्रचलदस्ति। अस्माभिः यत् पदं प्रदत्तं वर्तते वस्तुतः तत्र किञ्चित् लालित्यमपि वर्तते, बहुशास्त्रीयता। वस्तुतः डिसिप्लिन् इत्यस्य विषयः इति न भाति एव वस्तुतः अनुवादः। डिसिप्लिन् इत्युक्ते डिसैपल् यदि शिष्यः भवति तर्हि डिसिप्लिन् शास्त्रं स्यादेव। अतः यदि बहुशास्त्रीयता इत्यस्यैव पदस्य सर्वत्र प्रयोगः क्रियते चेत् अनेन कश्चन सन्देशः गच्छति यत् नायं सम्प्रत्ययः नूतनः नवीनः वर्तते। तथापि शिक्षानीतौ बहूनां पदानां प्रयोगः कृतः वर्तते। अन्यत् शिक्षाजगति अपि अवलोक्यते, पाठ्यक्रमेषु अपि अवलोक्यते। क्वचित् मल्टि डिसिप्लिन् इति शब्दः अस्ति, क्वचित् इंटर् डिसिप्लिन् इति शब्दः वर्तते, क्वचित् ट्रान्स् डिसिप्लिन् इति शब्दः वर्तते, क्वचित् क्रास् डिसिप्लिन् इति शब्दः वर्तते। किम् एते सर्वे शब्दाः पर्यायत्वेन स्वीक्रियन्ते वा अथवा एतेषां किञ्चित् भिन्नः सन्दर्भः अपि वर्तन्ते इति किञ्चित् अस्माभिः अवश्यम् अवलोकनीयम्। वस्तुतः यत् शिक्षानीतिं पश्यामः बहुभिः समीक्षकैः गणना कृता, उक्तं वर्तते मल्टिडिसिप्लिनरी इति शब्दः 16 वारम् आगतः, इंटर्डिसिप्लिनरी शब्दः 12 आगतः। परन्तु यदि अवलोकयामः तस्य भावनाम् अर्थं वा प्रयोजनं वा तर्हि पर्यायः अनुवादः एव अवलोक्यते, परन्तु तथा नास्ति। यथा मल्टिडिसिप्लिन् इति शब्दः वर्तते, तत् मल्टि इति शब्देन बहुविषयकता वर्तते। बहुविषयकता तत्तु अस्ति एव। प्रायः यदि स्नातककक्षायां अवलोकयामः अनन्तरं तत्र इतिहासः भवति, भाषा अपि भवति, अन्ये सर्वेपि विषयाः तत्र भवन्ति एव। आचार्यकक्षायां PG मध्ये प्रविशामश्चेत् कश्चन एकः विषयः तत्र आगच्छति। तर्हि बहुविषयकता इत्युक्ते अस्य अभिप्रायः कः वर्तते? अभिप्रायः अयमेव वर्तते यत् भिन्नः भिन्नः विषयः स्वीकरणीयः, परन्तु तेषां किञ्चित् यत् सीमा वर्तते तां सीमानं स्वीकृत्यैव विषयाः तत्र प्रवर्तिताः भवन्ति। इत्युक्ते
यदि वयं प्रारंभ स्टेजेस् सन्ति, विकासः कश्चन वर्तते, मल्टीडिसिप्लिनरी तः ट्रांसडिसिप्लिनरी पर्यन्तं। मल्टीडिसिप्लिनरी इत्युक्ते यत्र बहवः विषयाः अस्माभिः पठनीयाः, परन्तु इंटरडिसिप्लिनरी मध्ये किं भवति, यत् फोकस् केन्द्रं तु एकः एव विषयः वर्तते, परन्तु तत्र यदि अन्येषामपि विषयाणां समावेशः वर्तते चेत् सः अवश्यमेव अस्माभिः स्वीकरणीयः, पठनीयः इति। यथा शास्त्रेषु उच्यते, व्याकरणशास्त्रं वर्तते, व्याकरणशास्त्रमेव पठनीयं, परन्तु तदर्थं न्यायशास्त्रस्य, मीमांसाशास्त्रस्य अथवा साहित्यशास्त्र एतेषामपि उपयोगः। यदि ट्रांसडिसिप्लिनरी इति आगच्छति चेत् वस्तुतः किमपि नूतनः विषयः अस्माकं समक्षम् आगच्छति, नूतनता काचन आगच्छति। यतोहि सर्वेषामपि विषयाणां यः परिधिः वर्तते, या सीमा वर्तते, तस्य अतिक्रमणं भवति, अत्ययः भवति। कथं भवति इत्युक्ते, उदाहरणेन पश्यामः, यदि कश्चन दर्शनस्य अस्माकं विद्यार्थी यदि डेटा साइंस अपि पठति चेत् तर्हि डेटा साइंस अपि पठति एवं दर्शनमपि पठति, द्वयोः भिन्नः भिन्नः आशयः वर्तते, भिन्न भिन्न दृष्ट्या विषयः पठ्यते इति मल्टीडिसिप्लिनारिटी वर्तते। परन्तु यदि एतादृशः विषयः आगच्छति यत् प्रविधिशास्त्रस्य दर्शनं, फिलासफी ऑफ टेक्नोलॉजी, तर्हि इंटरडिसिप्लिनरी वर्तते। अधुना टेक्नोलॉजी यदि मुख्यतया वर्तते चेत् तस्य किं दर्शनं भवितुमर्हति, समाजशास्त्रस्य किं दर्शनं, मनोविज्ञानस्य अपि किं, सर्वस्यापि आधारः दर्शनं भवत्येव, एवम् अन्यत्रापि। तर्हि एतादृशः विषयः यदि पठ्यते तर्हि तत् इंटरडिसिप्लिनरी अथवा अंतर्वैषयिकत्वेन, अंतःशास्त्रीयत्वेन स्वीक्रियते। परन्तु यत्र टेक्नोलॉजी अपि आगच्छेत्, यत्र दर्शनमपि आगच्छेत्, परन्तु द्वयोः मिश्रणेन किञ्चित् नूतनं प्रकल्पितं स्यात् इति। उदाहरणार्थं फील्ड ऑफ सस्टेनेबिलिटी, अधुना यः विषयः अधुना आगतः, कुतः आगतः यथा वर्तते, वस्तुतः एतत् सर्वं स्वीकृत्य एव अस्माभिः प्राप्तः वर्तते। तर्हि अस्माभिः यदापि पाठ्यक्रमः निश्चेतव्यः तर्हि एतत् अवश्यम् अवधेयं, किं विषयाणां केवलं आवलीनिर्मेया वा 10 विषयाः स्युः अथवा विषयाणां मध्ये कश्चन सम्पर्कः स्यात्। यदा एकस्य विषयस्य विधिविज्ञानं स्वीकृत्य वयम् अन्यत्र प्रयोगं कुर्मः, तादृशी प्रणाली यावत् कालपर्यन्तम् अस्माभिः न निर्मीयते, मल्टीडिसिप्लिनर पाठ्यक्रम अस्ति इति वक्तुं न शक्यते। अतः अत्र निर्माणकाले अस्माकं सर्वनाथ झावर्यैः प्रायः निर्धारितं दर्शितमेव गतदिवसे, बहु तत्र समावेशः कृतः वर्तते। परन्तु बहुविषयकशिक्षायाः अभिप्रायः अयं वर्तते, प्रयोजनम् अयं वर्तते। यथा आचार्यैः गतदिवसे जगदीश शर्मवर्यैः उक्तम् आसीत् यत् ज्ञानम् अस्ति एव, विवेकः अपि अपेक्षितः वर्तते, प्रैक्टिस अपि अपेक्षितं वर्तते, तदर्थमपि अस्माभिः प्रयासः अस्माभिः करणीयः। अतः व्यवहारस्य कृते, प्रयोगस्य कृते अधिक कौशलशिक्षणस्य कृते अधिकः अवसरः देयः। तदर्थं डेटा साइंस, इन्फॉर्मेटिक्स एतत् सर्वम् आवश्यकं भवति। भारतीय ज्ञान परंपरायाः वस्तुतः या आवश्यकता वर्तते अधुना, सा अस्माभिः सर्वैः अनुभूयते अधुना, और युगमपि तस्य वर्तते। अधुना वस्तुतः केन्द्रीय संस्कृत विश्वविद्यालयानां दायित्वं वर्तते एतेषां तादृशरूपेण स्वरूपं किमपि पाठ्यक्रमस्य आगच्छेत्, न केवलं अस्माकं विश्वविद्यालयानां कृते एव, अपि तु यदा भारतीय ज्ञान परंपरायाः IIM मध्ये, IIT मध्ये प्रवेशः कारणीयः चेत् तत् अस्माकं दायित्वं वर्तते पाठ्यक्रम इत्यस्य दानं, प्रदानं, निर्माणम् इति। अतः तत्र अस्माभिः सर्वैः संस्कृतज्ञैः सम्भूय कार्यं करणीयम् इत्येव उक्त्वा विरमामि। धन्यवादः।